నేను చేసేదేముంది? నాహం కర్త హరికర్త, చేసేది చేయించేది అంతా ఆ శ్రీవారే కదా. श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि रङ्गेश विज्ञप्तिकरामयस्य चकारचक्रेश नुतिं निवृत्तये समाश्रयेऽहं वरपूरनीं यः तं कूरनारायणनामकं मुनिम् सौदर्शन्युज्जिहानादिशि विदिशि तिरस्कृत्य सावित्रमर्चिः बाह्याबाह्यान्धकारक्षत जगदगदङ्कारभूम्ना स्वधाम्ना दोःखर्जूदूरगर्जद्विबुधरिपुवधूकण्ठवैकल्यकल्या ज्वालाजाज्वल्यमाना वितरतु भवतां वीप्सया भीप्सितानि प्रत्युद्यातं मयूकैर्नभसि दिनकृतः प्राप्तसेरं प्रभाभिः भूमौ स्तोमे रविभिर्दिवि वरिवसितं दीप्तिभिर्देवधाम्नां भूयस्यैभूतदेव स्फुरतु सकलदिग्भ्रान्तसान्द्रस्फुलिङ्गं चाक्रं जाग्रत्प्रतापं त्रिभुवनविजयव्यग्रमुग्रं महस्तत् पूर्णे पूरैः सुधानां सुमहति लसतः सोमबिम्बालवाले बाहाशाकावरुद्धक्षिति गगनदिवश्चक्रराजद्रुमस्य ज्योतिश्चद्मा प्रवाळः प्रकटित सुमनः सम्पदुत्तं स लक्ष्मीं पुष्णन्नाशामुखेषु प्रदिशतु भवतां सप्रकर्षं प्रहर्षम् आरादारात् सहस्राद् विसरति विमदक्षेपदक्षाद्यदक्षात्
नाभेर्भास्वत्सनाभेर्निज विभव परिच्छिन्न भूमेश्च नेमेः आम्नाजैरेककण्ठैस्तुतमहिममहो माधवीजस्य केतेः तद्वो दिक्ष्वेधबालम् चतसृषु चतुरः पुष्यतात् पूरुषार्थान् श्यामम् धाम प्रसृत्या क्वचन भगवतः क्वापि बभ्रुः प्रकृत्या शुभ्रम् शेषस्य भासा क्वचन मणिरुचा क्वापि मस्यैव रक्तम् नीलम् श्रीनेत्रकान्त्या क्वचिदपि मिथुनस्यादिमस्येव चित्राम् व्यातन्वानम् वितानश्चिरमुपचिनुताच्छर्मवच्चक्रभानम् शंसन्त्युन्मेषमुच्चोषित परमहसो भास्वतः कैटबारेः इन्धे सन्ध्येव नक्तञ्चर विलजकरीजा जगद्वन्दनीजा बन्धूकच्चार बन्धुच्च विघटित घनच्छेदमेदस्विनी सा राथाङ्गी रश्मिभङ्गी प्रणुदतु भवताम् प्रत्यहोत्थानमेनः साम्यम् धूम्या प्रवृद्ध्या प्रकटयति नभस्तारकाजालकानि स्फौलिङ्गीम् यान्ति कान्तिम् दिशति यदुदये मेरुरङ्गारशङ्काम् अग्निर्मग्नार्चिरैक्यम् भजति दिननिशा वल्लभौ दुर्लभाभौ ज्वालावर्ता विवस्त प्रहरणपतिजम् धामवस्तद्धिनोतु दृष्टे दिव्योमचक्रे विकचन वजपा सन्निकाशे सकाशम् स्वर्भाणुर्भाणुरेष स्फुटमिति कलयन्नागतो वेगतोऽस्य निष्टप्तो जैर्निवृत्तो विदुमिव सहसा स्पष्टुमद्यापि नेष्टे घर्मांशुं ते घटन्तामहित विगतदे भानवो भास्वरावः देवम् हेमाद्रितुङ्गम् पृथुभुजशिखरम् बिभ्रतीम् मध्यदेशे नाभिद्वीपाभिरामामर विपिनवतीम् शेषशीर्षासनस्थाम् नेमिम् परिजाय भूमिम् दिनकलकिरणा दृष्टसीमः परीत्य प्रीत्यैवश्चक्रवालाचल इव विलसन् नस्तु दिव्यास्त्ररश्मिः एकम् लोकस्य चतुर्द्विविधमपनुदत्कर्मणम् रत्रिनेत्रम् दात्रर्थानाम् चतुर्णाम् गमयदरिगणम् पञ्चताम् षड्गुणाढ्यम् सप्ताच्चिशोषिताष्टापदनपकिरणश्रेणिरज्जद्दशाशम् पर्यस्याद्दश्यताङ्गावयव परिमृडज्योतिरीति सहस्रम् उच्छण्डे यच्छिखण्डे निबिडगति नभक्रोडमक्रोडतिद्याम् अभ्यस्य प्रौढतापग्लपित वपुरपो बिभ्रतिरभ्रपङ्क्तीः धत्ते शुष्यत्सुधोत्सो विधुरपमधुनः क्षौद्रकोशस्य साम्यम् रक्षन्तस्तप्रभोस्ते रचत सुचरित व्यष्टयो घृष्टयो वः पद्मौघो दीर्घिकाम्बस्य फणिधरदटे गैरिकाम्बुः प्रतापः सिन्दूरम् कुञ्जराणाम् दिशि दिशि गगने सान्ध्यमेघप्रबन्धः पारावारे प्रवाळो वनभुविचरथा प्रेक्ष्यमाणः प्रमुग्धैः साधिष्टम्ब प्रमोदम् जनयतु जनजद्वेषिणस्तैषराशिः भानोद्वितीरा स्फुरति कुमुदिनी मित्रते कुत्र तेजः तारास्तारादधीरोऽस्यनलन भवतः स्मैरभैरम्बदार्चिः शंसन्तीर्थम् नवत्ताः यदुदय समदे चक्रराजाम् शवस्ते युष्माकम् प्रौढताप प्रभव भवगदापक्रमाय क्रमन्ताम् जग्द्वाकर्णेषु दूर्वाङ्कुरमरि सुदृशामक्षुषु स्वर्वधूनाम् पीत्वा चाम्बश्चरन्त्यः सुवृषमनुगता वल्लभेनादिमेन गावो वश्चक्रबर्दुः परममृतरसम् प्रश्रितानाम् दुहानाः ऋद्धिम् स्वालोकलुप्तत्रिभुवनतमसः सानुबन्धाम् ददन्ताम् सेनाम् मघोणो महतिरणमुखे लम्भजम् लम्भजन्ति उत्सेकोष्णालुदोष्णाम् प्रथमदिविषदामावलीर्यावलीढे विश्वम् विश्वम्बराद्यम् रतपतधिपतेर्लीलया पालयन्ति वृद्धिः सादीधितीनाम् वृजिनमनुजनुर्मार्जयत्वार्जितम् वः तप्तास्वेनोष्मणेव प्रतिपटवपुषामस्त्रधारादयन्ति पराप्तेव क्षीबभावम् प्रतिशतमसकृत्तन्वती घूर्णितानि वंशास्ति स्फोटशब्दम् प्रकटयति पटोन्व्यापहन्त्याट्टहासान् भासावस्यन्दनाग प्रभु समुदयिनी स्पन्दताम् चिन्तिताय देवैरासेव्यमानो दनुज भटभुजा दण्डदर्पोष्पतप्तैः आशारोधोति लङ्घी लुटदुटुपटली लक्षडिण्डीर पिण्डः रिङ्गज्वालातरङ्गत्रुटित रिपुतरुव्रातपातोऽग्रमार्गः चाक्रोवशोचिरोघः शमयतु दुरितापह्नवम् दापवह्निम् भ्राम्यन्ती संशितानाम् भ्रमशमनकरीच्छन्न सूर्यप्रकाश सूर्यालोकानुरूपा रुपुहृदयतमस्कारिणी निस्तमस्का धारा सम्पादनी च प्रकटित दहना दीप्तिरस्त्रे शितुर्वः चित्राभद्राज विद्रावित विमत जना जायतामायताज निन्येवन्येव काशीदवशिखि जटिल ज्योतिषाजेन दाहम् कृत्यावृत्या विलिल्ये शलभ सुलभया यत्र चित्रप्रभावे
रुद्रोऽप्यद्रेर्दुहित्रा सह गहनगुहां यद्भयादभ्यदासीत् विश्याद्विश्वार्चितो वस्सुभमणिभृशं शौरिहेति प्रतापः उद्यन् बिम्बादुदारान्नयन जलहिमं मार्जगन्निर्झरीनाम् अज्ञानद्वान्तमूर्च्छाकरजरजनी भञ्जनव्यञ्जिताध्वा न्यकुर्वाणो ग्रहाणां स्फुरणमपहरन्नर्चितः पावकीडाः चक्रेशार्कप्रकाशो दिशतु दश दिशो व्यश्नुवादं यशोभः वर्गस्य स्वर्गधाम्नामपि तनुजनुषां विग्रहं निग्रहीतुं दातुं सद्यो बलानां श्रियमतिशगनीं भद्रपङ्गानुवृत्त्या योक्तुं ते दीप्यतेजाजुगपदपि पुरो भूतिमय्या प्रकृत्या सावोनुद्याद विद्यां दुतिरमृतरसस्यन्दिनी स्यान्दनाङ्गी दाहं दाहं सपत्नान् समरभुविलसद्भस्मनावर्त्मनायान् क्रव्यादप्रेतभूताद्यभिलषितमुषा प्रीतकापालिकेन कङ्कालैः कालदौतं गिरिमिव कुरुते यस्वकीर्तेर्विहर्तुं घृष्टिः सान् दृष्टिकम्बः सकलमुपनयत्वायुधाग्रेसरस्य दग्धानां दानवानां सपथितनिचयैः अस्तिभिः सर्वशुभ्राम् पृथ्वीं कृत्वापि भूयो नवरुधिरझरी कौतुकं कौणपेभ्यः कुर्वाणं बाष्पपूरैः कुचटटगिसृणक्षालनैस्तद्वधूनां पापं पापच्यमाणं शमयतु भवतां शस्त्रराजस्य तेजः मागान्मोषं ललाटानलगिति मदनद्वेषिणा ध्यायतेव स्रष्ट्रा पोन्निद्रवासाम्बुजदलपटलप्लोषमुत्पश्यतेव वज्राग्निर्मास्मनाशं व्रजति चकितेनेव शक्रेण बद्धैः स्तोत्रैरस्त्रेश्वरस्य द्यतु दुरितशतं द्योतमानाद्युतिर्वः शस्त्रास्त्रं शास्त्रवानां शलभकुजमिव ज्वालजालेलिहाना घोषैस्वैः क्षोभजन्ती विघटितभगवद्योगनिद्रान् समुद्रान् व्यूढोरप्रौढचारत्तुडितपटुरटत्कीकसक्षुण्णदैत्या नेमिः सौदर्शनीव श्रियमतिशयिनीं दाशतादाशताब्दम् धाराचक्रस्य तारागणकन वितति द्योति तद्युत्प्रचारा पारावाराम्बपूरक्वथन पिशिनुतोत्तालपातालयात्रा गोत्राद्रिस्फोटशब्द प्रकटित वसुधा मण्डली चण्डयाना पन्थानं वः प्रतिश्यात् प्रशमनकुशला पाप्मनामात्मनीनम् यात्रा यात्रातलोका प्रकटित वरुणत्रा समुद्रे समुद्रे सत्त्वा सत्त्वां सहोष्मा कृतसगुरगुरुस्पन्ददाना ददाना हानिन्दितानां जगति परिषदां दानवीनां नवीनां चक्रे चक्रेश नेमिः समुपहरतु सा सप्रभावप्रभावः यत्रामित्रान्दिदक्षौ प्रविशति बलिनो धामनिः सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैः शौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः कक्ष्यात्तौल्येन कद्रूथनजपणिमणीन् कल्यदीपस्य युञ्जन् पातालान्तःप्रपाती निखिलमपि तमस्वेन धाम्ना निगीर्य दैतेजप्रेरसीनां ममतिहृतिहृतप्रेयसां भूयसायः चक्राग्रीयाग्रदेशो दहतु विलसितं बह्वसां वंहसाम्बः कृष्णाम्बोधस्य भूषा कृतनयननयव्याहतिर्भार्गवस्य प्राप्ता मा वेदयन्ती प्रतिभटसुदृशामुद्भटां बाष्पवृष्टिम् निष्टप्ताष्टापदश्री सममरचमूगर्जितैरुज्जिहाना कीर्तिं वक्केतकीभिः प्रतिगतु सदृशीं चञ्चला चक्रधारा वप्राणां वेदनीं यः परिणतिमखिल श्लाघनीजां दधानः क्षुण्णां नक्षत्रमालां दिशि दिशि विकिरन् विद्युतातुल्यकक्ष्यः निर्याणेनोत्कटेन प्रकटयति नवं दानवारि प्रकर्षम् चक्राधीशस्य भद्रो वशयतु भवतां सप्रतिश्चित्तवृत्तिं नाकौकश्यत्तु जत्तु त्रुटन विघटितस्कन्दनीरन्धनिर्यन् अव्यक्रव्यास्रहव्यग्रसन रसलस ज्वाल जिह्वालवह्निं दृष्ट्वा सांयुगीनं पुनरपि विददत्याशिषो वीर्यवृद्ध्यै गीर्वाणा निर्वृणाना वितरतु सजजं विष्णुहेतु प्रतिर्वः धन्वाध्वन्यस्य धारा सलिलमिव धनं दुर्गतस्येव दृष्टिः जात्यन्धस्येव पङ्गोः पदविहृतिरिव प्रीणनी प्रेमभाजां पत्युर्माजाक्रियाजां प्रकटपरिणतिर्विश्वरक्षाक्षमायां मायामायामिनीं वस्तुटयतु महती नेमिरस्त्रेश्वरस्य त्राणं याविष्टपानां वितर्चितयया कल्प्यते कामपूर्तिः न स्थातुं यत्पुरस्तात् प्रभवति कलयाप्योषधीनामधीशः उन्मेषो
నేను చేసేదేముంది? నాహం కర్త హరికర్త, చేసేది చేయించేది అంతా ఆ శ్రీవారే కదా.